ईपीजी पाठशालायै सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीव गांधी परिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम CSSN मूर्ति अस्ति। परिभाषेन्दुशेखरे अभ्यासविकारेषु बाध्यबाधकभावो नास्ति, ताच्छीलिकेषु वासरूपविधिः नास्ति इति द्वे परिभाषे आश्रित्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः अजीगणत् इत्यत्र अनुपपत्तिप्रदर्शनम्, अभ्यासविकारेषु बाध्यबाधकभावो नास्ति इति परिभाषायाः ज्ञापकत्वं, परिभाषायाः अर्थविशेषप्रदर्शनं, वासरूपोस्त्रियाम् इति सूत्रस्य अनुपपत्तिप्रदर्शनं, वासरूपोस्त्रियाम् इत्यस्य अनित्यत्वप्रदर्शनम् इत्येवमाद्याः विचाराः अत्र प्रस्तूयन्ते। पूर्वस्मिन् पाठे उपसंजनिष्यमाणनिमित्तोऽपि अपवादः उपसंजातनिमित्तमपि अंतरंगं बाधते इति, अपवादो यद्यन्यत्र चरितार्थः तर्हि अंतरंगेण बाध्यते इति द्वयोः परिभाषयोः विचारः कृतः। तत्र उभयत्रापि अपवाद इति पदं वर्तते। कः अपवादः इति तु पूर्वं चर्चित एव सः विषयः। इदानीं यदि अपवादः क्वचित् क्वचित् स्थलेषु भवति चेत् तदानीं तस्य कीदृशः प्रभावः भवति इति विषये इदानीम् एका परिभाषा अस्माकं पाठे वर्तते। अभ्यासविकारेषु बाध्यबाधकभावः नास्ति इति। तस्याः परिभाषायाः अस्वीकारे का अनुपपत्तिः इति विषये इदानीं विचार्यते। तत्र परिभाषेन्दुशेखरकारः नागेशभट्टः परिभाषायाः आरम्भे अवतरणग्रन्थम् एवं प्रणीतवान्। नन्वेवम् अजीगणदित्यत्र गणेरीत्वं निरवकाशत्वात् हलादिशेषं बाधेत इति। यदि अभ्यासविकारेषु बाध्यबाधकभावः भवति चेत् तदानीम् अजीगणत् इति रूपं न सिद्ध्यति इति नागेशभट्टानाम् आशयः। अजीगणत् इति गणधातोः लुङ्लकारे रूपं, लुङ्लकारस्य प्रथमपुरुष एकवचनं। गणधातुः अयं चुरादिगणे अस्ति। गणसंख्याने इति धातुः। अस्य प्रथमपुरुष एकवचने लटि गणयति इति रूपं भवति। गणयति इति रूपम् एवं भवति। गणधातोः निच् प्रत्ययः अयं च चुरादिगणे अस्ति। अतः सत्यापपाश इत्यादिना चुरादिगणे विद्यमानस्य अस्य निच् प्रत्ययः, स्वार्थिकः निच् प्रत्ययः। निच् प्रत्यये गण इति धातुः अदन्तः अस्ति। अतः गण ई इति स्थिते अतो लोपः इत्यनेन अकारस्य लोपे सति गण ई इदानीं मेलने गणी इति भवति। इदानीम् अस्य सनाद्यन्ता धातवः इत्यनेन धातुसंज्ञायां वर्तमाने
लट्लकारे तस्य स्थाने तिप्रत्यये गणी ति गण इ गणी गणिति इति स्थिते इदानीम् अत्र कर्तरि शप् इत्यनेन विकरणः शप्रत्ययः शप्रत्यये सति गणी आ ति इदानीं सार्वधातुकार्थातकयोः इत्यनेन अङ्गस्य गुणे सति गणे आ ति एचोयवायावः इत्यनेन अयादेशे गणै आ ति गणयति इति रूपं भवति। अस्यैव धातोः लुङ्लकारे एवम् अजीगणत् इति रूपं भवति। अजीगणत् इति रूपं कथं भवति इति इदानीं किञ्चित् वयं परिशीलयामः। गणधातोः णिचि गण इ इत्यस्ति। इदानीं लुङ्लकारे तिप्रत्यये इकारस्य इतश्च इत्यनेन लोपे लुङ् लङ् लुङ् षोडदातः इत्यनेन धातोः अडागमे अगण इ तु इति स्थिते इदानीम् अत्र निस् चिलिप्रत्ययः विकरणः तस्य निस्रेदृसृभ्यः कर्तरि चङ् इत्यनेन ण्यन्तधातोः अस्य चिलेः चिङ् चिङ् इत्यत्र चकारङकारयोः इत्संज्ञायां लोपः भवति आ इति शिष्यते। तदानीं गण इ आ तु इति स्थिते इदानीं चङ्परकत्वात् चङि इत्यनेन धातोः द्वित्वं भवति। द्वित्वे सति आ गण गण इ आ तु इत्यस्ति। इदानीं हलादिशेषः इत्यनेन अभ्यासस्य आदिः हल् शिष्यते अन्ये हलः लुप्यन्ते इत्यनेन नकारस्य लोपे सति अग गण इ आतु ईचगणः इत्यनेन गणेः अभ्यासस्य ईत्वं स्यात् इत्यनेन ईत्वे सति अनन्तरं कुहोश्चुः इत्यनेन अभ्यासकवर्गहकारयोः चवर्गादेशः स्यात् इत्यनेन खवर्गीयगकारस्य चवर्गीयः जकारः भवति। जकारे सति अजीगण इ आत् नेरण्टि इत्यनेन निलोपे सति अजीगणत् इति रूपं भवति। अत्र इयं शङ्का यदि आ गण गण इ आतु इत्यवस्थायाम् ईचगणः इत्यनेन गणेः अभ्यासस्य ईत्वं स्यात् इत्यनेन ईत्वं प्राप्नोति। हलादिशेषः इत्यनेन अभ्यासस्य आदिः हल् शिष्यते अन्ये हलः लुप्यन्ते इत्यनेन लोपः प्राप्नोति। इदानीम् अनयोः द्वयोः शास्त्रयोः मध्ये किं शास्त्रम् अत्र प्रवर्तते इति चिन्तयामश्चेत् हलादिशेषः इति सूत्रं सामान्यसूत्रमस्ति। सर्वत्र हलादिशेषः इति सूत्रस्य प्रवृत्तिः भवति। ईचगणः इति सूत्रं तावत् केवलं गणधातोरेव भवति। अतः विशिष्य ईचगणः इति सूत्रेण अत्र ईकारः विशिष्य विहितः। अतः अत्र ईचगणः इति सूत्रेण विधीयमानं ईत्वम् अपवादशास्त्रं भवति। अतः अपवादत्वात् प्रथमतः अत्र ईचगणः इत्यनेन ईत्वं प्रवर्तते चेत् तदनन्तरं हलादिशेषः न स्यात्। यदि हलादिशेषः प्रथमतः भवति चेत् तदानीं गणरूप अभ्यास एव नास्ति। अतः ईचगणः इत्यनेन ईत्वं न प्राप्नोति। तमेव आशयं मनसि निधाय अत्र हलादिशेषे ईत्वं न प्राप्नोति इति शङ्का कृता। अतः इदानीम् अभ्यासेपि तत्र
निरवकाशत्वात् यदि गणेरीत्वं प्रवर्तते चेत् हलादिशेषं बाधते चेत् तदानीं गणेरीत्व अनन्तरं हलादिशेषः न स्यात्। हलादिशेषे यदि हलादिशेषः पूर्वं प्रवर्तते चेत् तदानीम् ईत्वं न प्राप्नोति। अतः अजीगणत् इति रूपं न सिद्ध्यति इति शङ्का अत्र उत्पन्ना। अत्र एवं कर्तुं न शक्यते वा इति एकः अत्र पृच्छति। अत्र स्थानिवद्भावेन हलादिशेष अनन्तरम् इदानीम् अगण् गण् इ आत् इत्यवस्थायां तत्र हलादिशेष अनन्तरं गण् रूपाभ्यासः नास्ति। अतः ईचगणः इति सूत्रस्य प्रवृत्तिः तत्र न स्यात् इति खलु भवतः शङ्का। तत्र एवं न, तत्र हलादिशेष अनन्तरमपि ग इत्यस्यापि गण् रूपाभ्यासत्वम् आनेतुं शक्यते खलु। अतः गण् रूपाभ्यासः भवति, हलादिशेष अनन्तरमपि ईत्वं प्रवर्तते एव इति चेत् तत् तथा स्थानिवद्भावेन आनेतुं गकारे गण् रूपाभ्यासत्वम् आनेतुं न शक्यते इति सिद्धान्ति वदति। कथम् इति चेत् अभ्यासः निरर्थकः। अतः अनर्थकत्वेन अर्थवत्येव तत्र स्थानिवद्भावः प्रवर्तते। अस्य अर्थवत्वाभावात् स्थानिवद्भावः न प्रवर्तते। अतः अत्र स्थानिवद्भावेन गकारे गण् रूपाभ्यासत्वम् आनेतुं न शक्यते। अतः हलादिशेष अनन्तरम् ईत्वमेव न प्रवर्तेत। अस्तु, स्थानिवद्भावः न प्रवर्ततां नाम हलादिशेष अनन्तरम् एकदेशविकृतमनन्यवत् इति परिभाषया गण् रूपाभ्यासत्वं गकारे आनयामः। तथा चेत् इदानीं पुनः ईचगणः इति सूत्रं प्रवर्तते एव इति चेत् तदानीमपि अत एकदेशविकृतन्यायेनापि गण् रूपाभ्यासत्वम् आनेतुं न शक्यते इति सिद्धान्ते वदति। कथमिति चेत् ईचगणः इति सूत्रे गणः इत्युक्तम्। अत्र गण इति अक्तपरिमाणमस्ति। अक्तपरिमाणग्रहणे नायं न्यायः इति ग्रन्थकारेण उक्तम्। अतः एकदेशविकृतन्यायेनापि तत्र आनेतुं न शक्यते। अतः आ गण् गण् इ आत् इति स्थिते हलादिशेषेण नकारनिवृत्तौ गण् रूप अभ्यासस्य अभावात् ईत्वं निरवकाशं भवति। अतः गणेरीत्वं निरवकाशत्वात् हलादिशेषं बाधेत। अतः अपवादत्वात् नकारस्य ईत्वे सति आ ग ई गण् आत् इति भवति। तदानीं यदा ईत्वं कृतं, ईत्वस्य अभ्यासे विद्यमान गकारोत्तरवर्ति अकारस्य उभयोः नाम अकार इकारयोः गुणे गे इति भवति। तदनन्तरम् अभ्यासस्य ह्रस्वः इति सूत्रेण ह्रस्वे गि इति भवति। कुहोश्चुः इत्यनेन गकारस्य जकारे सति अजि गणत् इति रूपं भवति। अत्र अस्य अग्लोपित्वाभावात् सन्वल्लघुनिचङ् परे अनग्लोपे इति कथनात् अत्र दीर्घोलगोः इत्यनेन दीर्घः न प्रवर्तते। न प्रवर्तते चेत् अजिगणत् इति अनिष्टं रूपं स्यात्। अस्माकं तु अभिलषितं रूपमस्ति अजीगणत्। इदानीम् अजिगणत् इति अनिष्टं रूपं प्राप्नोति। अतः एतादृश अनिष्टरूपवारणाय एषा परिभाषा प्राचीनैः आरब्धा। अभ्यासविकारेषु
बाध्यबाधक भावो नास्ति इति। अभ्यास संबंधी विकारेषु अभ्यासस्य विकारः अभ्यास विकारः तेषु अभ्यास विकारेषु अभ्यास संबंधी विकारेषु बाध्यबाधक भावः नास्ति। बाध्यबाधक भावः नास्ति इति कथनात् अत्र गणेरीत्वं निरवकाशत्वात् हलादिशेषं न बाधते इति। अतः इष्टम् अजीगणत् इति रूपं सिद्ध्यति इति। परिभाषायाः अर्थं किञ्चित् वयं परिशीलयामः। अभ्यासस्य विकारः अभ्यास विकारः तेषु अभ्यास विकारेषु इत्युक्तं तत्र षष्ट्याः सम्बन्धार्थकत्वम्। अभ्यास संबंधी आदेशरूपं कार्यं तस्मिन् कर्तव्ये बाध्यबाधक भावः न भवति इत्यर्थः। प्रकृते अत्र इदानीम् अभ्यास संबंधी आदेशरूपं कार्यमस्ति ईत्वम्। अतः तस्मिन् कर्तव्ये बाध्यबाधक भावः नास्ति। एवमेव हलादिशेषः लोपरूप आदेशः आदेशकार्यं तदस्ति। अतः एतादृशेषु कार्येषु अत्र बाध्यबाधक भाव अभावात् उभयमपि प्रवर्तते इति। इदानीम् ईचगणः इति सूत्रे अत्र लोपोऽभ्यासस्य इति सूत्रात् अभ्यासस्य इत्यन वर्तते। अभ्यासस्य इति षष्ठी गणः इति षष्ट्यन्तस्य विशेषणं। तदानीं समानाधिकरणविशेषणं वा व्यधिकरणविशेषणं वा इति चेत् गणः इति अभ्यासस्य इत्यस्य समानाधिकरणविशेषणं भवति इति प्रथमतः यदि वयं चिन्तयामश्चेत् तदानीं किं भवति? गणरूपः यः अभ्यासः तस्य इत्वं भवति इत्यर्थः लभ्यते। इदानीं यदा हलादिशेषः कृतः तदानीं गणरूपाभ्यासः न भवति। अतः गणरूपाभ्यासस्य अभावात् ईत्वं न स्यात्। अतः हलादिशेष अनन्तरमपि ईत्वं तत्र प्रवर्तनीयम् इति चेत् समानाधिकरणविशेषणे दोष एव। अतः व्यधिकरणविशेषणं क्रियते। व्यधिकरणविशेषणे सति गणधातु संबंधी यो अभ्यासः तस्य ईत्वं भवति इत्यर्थः वर्ण्यते। तथा चेत् हलादिशेष अनन्तरमपि गणधातु ग केवल गकारे गणधातु संबंधी अभ्यासत्वम् अस्ति। अतः हलादिशेष अनन्तरमपि ईत्वं प्रवर्तते इति कथंचित् ईचगणः इति सूत्रार्थविषये किञ्चित् परिवर्तनं कृत्वा अत्र ईचगणः इति सूत्रस्य प्रवृत्तिं कृत्वा अजीगणत् इति रूपं साधनीयम् इति। अस्याः परिभाषायाः ज्ञापकं किम् इति ज्ञापकत्वविषये किञ्चित् इदानीं परिशीलनं क्रियते। दीर्घोकितः इति सूत्रस्थम् अकिद्ग्रहणम् अस्याः परिभाषायाः ज्ञापकं भवति इति ग्रन्थकारः अभिप्रैति। दीर्घोकितः इति सूत्रस्य अर्थः एवं वर्तते। अकितः अभ्यासस्य दीर्घः स्यात् यङि यङिलुकि च अटाट्यते इति उदाहरणम्। अटाट्यते इति यङन्तं कुत्सितम् अटति यतोहि अटगतौ इति गत्यर्थकः अस्ति अयम्। अतः नित्यं कौटिल्ये गतौ इत्यनेन गत्यर्थकानां कौटिल्ये एव यङ् प्रत्ययः भवति इति सूत्रकारेण निर्णयः कृतः। अतः कुत्सितम् अटति इत्येव विग्रहवाक्यं वक्तव्यम्। अस्मिन् अर्थे सूचि सूत्रिमूर्त्यट्यर्त्य सूर्णोतिभ्यो यङ् वाच्यः इति वार्तिकेन अटधातोः यङ् प्रत्ययः। यङ् प्रत्यये अजादेर्द्वितीयस्य
इति अनुवर्तमाने संज्ञकोः इच्छनेन यङन्तस्य द्वित्वम् संज्ञकोः इच्छनेन सनिपरे यङिपरे इति न सन्नन्तस्य यङन्तस्य च द्वित्वं भवति इति कथनात् अत्र ट्यशब्दस्य द्वित्वं भवति द्वित्वे अनन्तरं हलादिशेषे अटट्य हलादिशेषे अटट्य इत्यवस्थायाम् अनेन सूत्रेण अभ्यास अकारस्य दीर्घे अभ्यासे टकारः अस्ति टकारोत्तरवर्ती अकारस्य दीर्घे सति अटाट्य इति जाते यङन्तत्वात् अस्य सनाद्यन्ताधातवः इत्यनेन धातुसंज्ञायां ततः कर्तरि लटि आत्मनेपदे प्रथमपुरुष एकवचने तत्र तप्रत्यये टितात्मनेपदानां टेरे इत्यनेन एत्वे शपि अटाट्यते इति रूपं भवति अत्र सूत्रे दीर्घोकितः इति सूत्रे अकिद्ग्रहणस्य किं प्रयोजनम् इति चेत् अकिति इति कथनात् किति दीर्घवारणं प्रयोजनम् यथा यं यम्यते इति तत्र यमधातुः अस्ति यम उपरमे इति धातुः अस्ति तस्य धातोरेकाचो हलादेः क्रियासमभिहारे यङ् इत्यनेन यङ् प्रत्ययः यङ् प्रत्यये संज्ञकोः इत्यनेन द्वित्वे अभ्यासकार्ये हलादिशेषे या यमु या इति जाते दीर्घोकितः इत्यनेन अभ्यासस्य अकितोऽभ्यासस्य दीर्घस्याद् यङि यङिलुकि च इत्यनेन दीर्घः प्राप्नोति नुगतोऽनुनासिकान्तस्य अनुनासिकान्तस्य अङ्गस्य यो अभ्यासः अदन्तः तस्य नुक् स्यात् इति नुगतोऽनुनासिकान्तस्य इति सूत्रस्य अर्थः तेन अनुनासिकान्तम् अङ्गम् अस्ति तत्र अभ्यासः अदन्तः इदानीम् अस्ति य इति अतः तस्य इदानीं नुगागमः प्राप्नोति नुक् कित्तु कित्वात् अन्तावयवत्वेन प्राप्नोति अन्तावयवत्वेन प्राप्नोति अतः इदानीम् अभ्यासस्य नुगागमः प्राप्नोति नुगागम तत्र दीर्घं बाधित्वा नुगागमे सति नुक् नाम अनुस्वार एव नुगिते अनुस्वारोपलक्षणम् इति सिद्धान्तकौमुदी अतः अनुस्वारे सति यं यमु य इति जाते तस्य लटि यङः ङित्वात् अनुदात्तङ्गितात्मनेपदम् इत्यनेन आत्मनेपदे प्रथमपुरुष एकवचने तप्रत्यये टितात्मनेपदानां टेरे इत्यनेन एत्वे शपि यं यम्यते इति रूपं भवति इदानीं शङ्का एषा अस्ति या यमु य इत्यवस्थायाम् अभ्यासस्य इदानीं दीर्घः मा भूत् इत्येतदर्थम् अकिद्ग्रहणं कृतम् इदानीम् अभ्यासः कित् नास्ति अतः अत्र दीर्घः प्राप्नोति दीर्घे प्राप्ते तत्र दीर्घवारणार्थम् अकिद्ग्रहणं कृतम् यदि पूर्वं नुगागमः स्यात् तदा यदि नुगागमः स्यात् तदा यम् इति भवति अभ्यासस्य अजन्तत्वमेव नास्ति अजन्तत्वाभावादेव दीर्घस्य प्राप्तेरेव अभावे तत्र दीर्घवारणार्थं क्रियमाणम् अकिद्ग्रहणं व्यर्थम् तद्व्यर्थीभूय इमां परिभाषां ज्ञापयति अभ्यासविकारेषु बाध्यबाधकभावः नास्ति इति ज्ञापितायां किं भवति इति चेत् अस्यां परिभाषायां नुग्दीर्घयोः बाध्यबाधकभाव अभावात्
इदानीम् अनया परिभाषया नुग्दीर्घयोः उभयोः बाध्यबाधकभावः नास्ति इति कथनात् आदौ दीर्घे प्राप्ते प्रथमतः एव दीर्घः प्राप्नोति दीर्घे प्राप्ते तद्वारणार्थम् अकिद्ग्रहणं स्वांसे चरितार्थम् एवं रीत्या अत्र दीर्घोकितः इति सूत्रस्थम् अकिद्ग्रहणं व्यर्थीभूय इमां परिभाषां ज्ञापयति ज्ञापनोत्तरम् अकिद्ग्रहणम् एवं स्वांसे चरितार्थं भवति इति। अत्र कश्चन विशिष्टः विचारः ग्रन्थकारेण उपस्थापितः। स च विचारः एतादृशः अस्ति, वस्तुतः सर्वत्र पूर्वशास्त्रापेक्षया परशास्त्रस्य प्राबल्यं, परशास्त्रापेक्षया नित्यशास्त्रस्य अन्तरङ्गशास्त्रस्य च प्राबल्यं शास्त्रे सर्वत्र दृश्यते। परन्तु अभ्यासविकारेषु पूर्वशास्त्रापेक्षया परशास्त्रस्य प्राबल्यं नास्ति, परशास्त्रापेक्षया अन्तरङ्गस्यापि प्राबल्यं नास्ति इति ग्रन्थकारः इमां पंक्तिं लिखितवान्। इयं परान्तरङ्गादीनामपि अबाधकत्वबोधिका इति। अतः उत्सर्गापवादयोरेव बाध्यबाधकभावः नास्ति इत्येव न, परशास्त्रेण पूर्वशास्त्रस्य बाधो न भवति, आन्तरङ्गशास्त्रेण परशास्त्रस्य बाधोऽपि न भवति इत्यपि अनया परिभाषया बोध्यते इति। अन्यत्र पूर्वशास्त्रापेक्षया परशास्त्रस्य प्राबल्यं, परशास्त्रापेक्षया अन्तरङ्गस्य प्राबल्यं च दृश्यते, अभ्यासविकारेषु तु न तथा नास्ति इति ग्रन्थकर्तुः निगूढः आशयः। अत्र परशास्त्रेण पूर्वशास्त्रस्य बाधो न इत्यस्य उदाहरणत्वेन अचीकरत् इति रूपमपि ग्रन्थकारः प्रदर्शयति। अचीकरति इति रूपसिद्धिः एवं भवति। कृधातोः ण्यन्तात् लृङ् प्रथमपुरुष एकवचने तिप्रत्यये सति कृ ई तु तत्र इतश्च इत्यनेन इकारस्य लोपः। इदानीं धातोः अडागमः, तदनन्तरं विकरणः चिलिङि इत्यनेन चिलिप्रत्ययः, तस्य निस्रिदृशृभ्यः कर्तरि चङ् इत्यनेन चङ् आदेशः। इदानीम् एवमस्ति स्थितिः, अ कृ ई आ त इति। इदानीं निच्परकत्वेन धातोः अचोयिनिति अजन्ताङ्गस्य वृद्धिः स्यात्, इति निति च प्रत्यये परे इचनेन वृद्धिः भवति। सा च वृद्धिः वुरण्रपरः इचनेन रपरत्वेन भवति। तथा सति एवं भवति अकार ई आ त इति। इदानीं चङि इचनेन द्वित्वे धातोः द्वित्वे सति हलादिशेषे अभ्यासस्य कुहोश्चुः इचनेन चुत्वे आ च कार ई आत् इति स्थिते सन्वल्लघुनिचङ् परे अनग्लोपे इचनेन सन्वद्भावः भवति। सन्वद्भावे नौचङ्ग्युपधाया ह्रस्वः इचनेन उपधा ह्रस्वः। उपधा ह्रस्वः कुत्र भवति? चेङि परे नौ यदङ्गं तस्य उपधायाः ह्रस्वः भवति इति। पूर्वं कार् इति वृद्धौ कार् इति जातं खलु, तत्र ककारोत्तरवर्ति आकारस्य इदानीं ह्रस्वः भवति। ह्रस्वे सति अचकर् ई आत् इति जाते सन्यतः इचनेन शनिपरे अत इत्स्यात् इचनेन अकारस्य इत्वे दीर्घो लघोः इचनेन अभ्यास इकारस्य दीर्घे सति नेरण्टि इचनेन निलोपे अचीकरत् इति रूपं भवति।
अत्र आ च कार् इ आत् इत्यवस्थायां तत्र केवलम् एवं वृद्धिः कृता अनन्तरं द्वित्वादिकार्याणि कृतानि तदानीं स्थितिः एवम् अस्ति आ च कार् इ आत् अस्याम् अवस्थायां सन्वद्भावः प्राप्नोति दीर्घो लघोः इत्यनेन दीर्घः प्राप्नोति दीर्घो लघोः इति सूत्रं सन्वद्भाव विषये प्रवर्तते इति कथनात् प्राप्तिः अस्ति अत्र दीर्घो लघोः इति सूत्रं यद्यपि परं तथापि अभ्यास विकारेषु पूर्वशास्त्रापेक्षया परशास्त्रस्य प्राबल्यं नास्ति इति बोधनात् पूर्वशास्त्रं सन्वद्भाव एव प्रवर्तते यद्यपि द्वयोः शास्त्रयोः स्वस्वविषयेषु चारितार्थ्यमस्ति यथा सन्वद्भावस्य अचिक्षणत् इत्यत्र दीर्घो लघोः इत्यस्य अप्राप्तिस्थले सन्वद्भावस्य चारितार्थ्यमस्ति यतोहि तत्र क्षणधातुः अस्ति अतः दीर्घो लघोः इत्यस्य प्राप्तिः नास्ति दीर्घो लघोः इति सूत्रस्यापि अनूनवत् इत्यत्र सन्वद्भाव अप्राप्तिस्थले चारितार्थ्यमस्ति तथापि अत्र अन्यत्र चरितार्थयोः द्वयोः शास्त्रयोः एकस्मिन् लक्ष्ये प्रवृत्तौ तदानीं विप्रतिषेधे परं कार्यम् इत्यनेन परशास्त्रस्य तत्र प्राबल्यं वक्तव्यं तथापि अत्र परशास्त्रस्य प्राबल्यं नास्ति अभ्यासविकारेषु इति अंतरंगेण परशास्त्रस्य बाधः न इत्यस्य उदाहरणत्वेन मीमांसते इति रूपं प्रदर्शयति ग्रन्थकारः मीमांसते इति रूपं कथं भवति इति चेत् मानपूजायाम् इति धातुः अस्ति तस्य मान् बदधान् शान्भ्यो दीर्घश्चाभ्यासस्य इति सूत्रेण मानेः जिज्ञासायाम् इति वार्तिकेन सन्प्रत्यये संज्ञोः इत्यनेन द्वित्वे हलादिशेषे अभ्यासह्रस्वे मान सा इति जाते संज्ञतः इत्यनेन अभ्यासस्य इत्वे मान् बदधान् शान्भ्यो दीर्घश्चाभ्यासस्य इत्यनेन दीर्घे अभ्यासस्य दीर्घे सति अनुस्वारे लटि प्रथम पुरुष एकवचने मीमांसते इति रूपं भवति अत्र माना सा इति स्थिते इत्वं प्राप्नोति दीर्घ प्राप्नोति संज्ञतः इत्यनेन इत्वं प्राप्नोति मान् बदधान् शान्भ्यो दीर्घश्चाभ्यासस्य इत्यनेन दीर्घ प्राप्नोति दीर्घः इत्वे कृते अकृते भी भवति अतः दीर्घकार्यं नित्यं भवति इत्वन्तु दीर्घे अकृते एव भवति दीर्घे कृते तु अतः अभावात् न नित्यं दीर्घे कृते तु अकार एव नास्ति अतः न प्रवर्तते अपरनिमित्तकत्वेन अन्तरङ्गत्वेन दीर्घः अन्तरङ्गः भवति अतः अंतरंगत्वात् दीर्घः अत्र स्यात् परन्तु इदानीम् अभ्यास विकारेषु अंतरंगशास्त्रेण नित्यशास्त्रं न बाधते इति अंगीकारेण अत्र पूर्वम् इत्वं भवति अनन्तरं दीर्घे सति मीमांसते इति इष्टं रूपं सिद्ध्यति अतः अभ्यास कार्य विषये पूर्वशास्त्रापेक्षया परशास्त्रस्य प्राबल्यं नास्ति नित्यशास्त्रापेक्षया अंतरंगशास्त्रस्य प्राबल्यं नास्ति इति बोधनात् अचीकरत् मीमांसते इत्यादि रूपाणि सिद्ध्यन्ति इति ग्रन्थकारस्य आशयः अत्र परिभाषायाः अर्थविषये कैयटाचार्याः एवं वदन्ति अत एकहल् मध्ये अनादेशादेर् लिटि इति सूत्रभाष्यस्य व्याख्यान संदर्भे
तेषाम् आशयः एवं वर्तते। यत्र एकैकप्रवृत्त्युत्तरमपि सर्वेषां प्रवृत्तिः तत्रैव इदम् इति परिभाषेन्दुशेखरे पंक्तिः वर्तते। अत एकहल् मध्ये अनादेशादेर्लिटि इति सूत्रे कैयटः एवमाह अभ्यास विकारेषु बाधकाः न बाधन्ते इत्येतत्तु यत्र सर्वेषां प्रवृत्तिः तत्र आश्रियते। यद्यपि कृते दीर्घत्वे एव अभ्यासलोप प्रसंगः तथापि एत्वाभ्यासलोपयोः कृतयोः दीर्घत्व अप्रसंगः इति विरुद्धत्वात् अबाधकत्वाभावः इति कैयटाचार्याणां पंक्तिः। अतः एकैकशास्त्रप्रवृत्त्यनन्तरम् उत्तरं सर्वेषां यत्र प्रवृत्तिः तत्रैव अस्याः परिभाषायाः प्रवृत्तिः इति कैयटस्य आशयः इति वक्तुं शक्यते। ग्रन्थकारस्तु वदति कैयटोक्तम् अयुक्तम् इति। तत्र कारणमेतदस्ति, अस्याः परिभाषायाः ज्ञापकमस्ति दीर्घोकितः इति सूत्रस्थम् अकिद्ग्रहणम् इति। अकिद्ग्रहणं कथं ज्ञापकं भवति इति पूर्वं निरूपितम्। इदानीं तत्र दीर्घोकितः इति सूत्रार्थं परिशीलयामश्चेत् तत्र यत्र उभयोः शास्त्रयोः युगपदेव प्रवृत्तिः अस्ति तत्र, अतः धर्मिग्राहकमानविरोधात् कैयटोक्तम् असङ्गतम् इति ग्रन्थकारः अभिप्रैति। धर्मिग्राहकमानविरोधात् इति तत्र पंक्तिः अस्ति। तस्याः पंक्तेः कः अर्थः इति चेत् धर्मः आशा प्रवृत्तिः तद्ग्राहकं सूत्रं धर्मी भवति तद्विरोधात्, अतः ज्ञापकविरोधात् ज्ञापकसूत्रविरोधात् कैयटोक्तम् अयुक्तम् इति। परिभाषाज्ञापकसूत्रप्रवृत्तिनिमित्ततुल्यविषयत्वम् इत्यर्थः। गुणोयङ्लुकोः इति सूत्रे भाष्ये अस्याः परिभाषायाः उदाहरणत्वेन यम्यम्यते इति रूपं प्रदर्शितम्। तत्र कैयटोक्तरीत्या एकैकस्य प्रवृत्त्युत्तरं सर्वेषां प्रवृत्तिः नास्ति, अतः तद्भाष्यविरोधात् कैयटग्रन्थः परिशीलनीयः इति। गुणोयङ्लुकोः इति सूत्रे भाष्ये अस्याः परिभाषायाः उदाहरणत्वेन यम्यम्यते इति रूपं प्रदर्शितम्। तत्र नुगागम अनन्तरं दीर्घस्य प्राप्तिरेव नास्ति, अतः तत्र कैयटोक्तरीत्या एकैकस्य प्रवृत्त्युत्तरं सर्वेषां प्रवृत्तिः नास्ति, अतः तद्भाष्यविरोधात् कैयटग्रन्थः परिशीलनीयः इति ग्रन्थकर्तुः आशयः। एवं रीत्या अभ्यासविकारेषु बाध्यबाधकभावः नास्ति इति परिभाषायाः विचारः कृतः। सम्प्रति अस्मिन् पाठे द्वितीया परिभाषा अस्ति ताच्छीलिकेषु वासरूपविधिर्नास्ति इति। तस्याः परिभाषायाः विचारः इदानीं प्रस्तूयते। वासरूपो स्त्रियां वा असरूपः अस्त्रियाम् इति पदविभागः। असरूपः अपवादप्रत्ययः उत्सर्गस्य वा बाधकः भवति। अस्त्रियां स्त्रियां तिन् इत्यधिकारे तु न, नाम स्त्रियां तिन् इत्यधिकारे तु विकल्पेन बाधकत्वं न, नित्यं बाधकत्वं भवति इति। कौमुद्यां सूत्रार्थः एवं विद्यते। असरूपः अपवादप्रत्ययः उत्सर्गस्य बाधको वा स्यात् स्त्रियधिकारोक्तं विना इति। इदं सूत्रं परिभाषासूत्रम् इति। अतएव शब्देन्दुशेखरे नागेशभट्टाः लिखन्ति
यत्र असरूपप्रत्ययविधानं तत्र वा इत्युपतिष्ठते इति एषा पदोपस्थापिका परिभाषा इत्यपि शेखरकाराणाम् आशयः। इदानीम् अस्य सूत्रस्य एकम् उदाहरणं प्रदर्शनीयमिति चेत् नुल्तृचौ इति सूत्रेण धातोः नुल् प्रत्ययः तृच् प्रत्ययः इति उभौ प्रत्ययौ तत्र प्रोक्तौ। युगपदज्ञाप्रीकिरः कः इति सूत्रेण युगपदेभ्यः ज्ञाधातोः प्रीधातोः कृधातोश्च कप्रत्ययः विहितः। नुल्तृचौ उत्सर्गौ प्रत्ययौ युगपदज्ञाप्रीकिरः कः इति कप्रत्ययः अपवादप्रत्ययः। एतौ नाम उत्सर्गौ नुल्तृचौ अपवादः कप्रत्ययः एतौ असरूपौ अतः विकल्पेन बाधकत्वं भवति। इदानीं क्षिपधातुः अस्ति, क्षिपधातुः युगपदकः अस्ति, अतः अस्य युगपदकत्वात् कप्रत्यये सति क्षिपः इति रूपं भवति। वस्तुतः तत्र लघूपदगुणस्य प्राप्तिः अस्ति, कप्रत्ययः कित्, कित्वात् किङिति चेति निषेधात् गुणः न भवति, क्षिपः इति रूपं भवति। अयञ्च असरूपः अपवादप्रत्ययः नुल्तृचोः, अतः क्षिपधातोः तृच् प्रत्यये क्षिपुता लघूपदगुणे क्षेप्ता इति रूपं भवति। क्षिपधातोरेव नुल् प्रत्यये क्षिपु उ युवोरणाकौ इत्यनेन अकादेशे पुगन्तलघूपदस्य च इत्यनेन लघूपदगुणे क्षेपकः इति रूपं भवति। एवञ्च असरूपापवादप्रत्ययः उत्सर्गस्य विकल्पेन बाधकः भवति इति कथनात् क्षिपधातोः नुल् प्रत्यये रूपं भवति, तृच् प्रत्यये घटितरूपं भवति, कप्रत्यये घटितरूपमपि भवति। क्षेपकः क्षेप्ता क्षिपः इति। ताच्छीलिकेषु तु वासरूपविधिः नास्ति इति। यदि उत्सर्गापवादौ स्वरूपौ तर्हि नित्यमेव बाधः, यदि असरूपौ चेत् पूर्वोक्तरीत्या विकल्पेन बाधः, यत्र तु स्वरूपौ तत्र नित्यमेव बाधः। यथा कर्मण्यन् इत्यनेन अण् प्रत्ययः विहितः, कर्मण्युपपदे धातोः अण् प्रत्ययः विहितः। आतोऽनुपसर्गे कः इत्यनेन अनुपसर्गे सुप्युपपदे आदन्तात् धातोः कप्रत्ययः विहितः। अयञ्च कप्रत्ययः अपवादप्रत्ययः, परन्तु काणोः नित्यमेव बाधः। तत्र कारणं यद्यपि कप्रत्ययः अण् प्रत्ययः भिन्नौ इव भातः, परन्तु अतः अनुबन्धकृतम् अनुबन्धकृतम् असारूप्यं शास्त्रे नाश्रीयते इति कथनात् अत्रापि अकार एव शिष्यते, तत्रापि अकार एव शिष्यते, अतः स्वरूपत्वेन नित्यमेव बाधः भवति। अतः गां ददाति इत्यर्थे गोदः इत्येव रूपं भवति, न तु अनन्तरूपम्। आक्वेस्तच्छील तद्धर्म तत्साधुकारिषु इत्यनेन तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु प्रत्ययाः प्रोक्ताः। तत्रैव तृन् इत्यनेन तृन् प्रत्ययः विहितः। तच्छील तद्धर्म तत्साधुकारिष्वेव अर्थेषु तृन् इत्यनेन तृन् प्रत्ययः विहितः। कर्ता कटान् इति उदाहरणं। कृधातोः तृन् प्रत्यये सति कृ तृ तृणः आर्धातकत्वेन सार्वधातुकार्धातुकयोः इत्यनेन गुणे सति कर्ता इति रूपं भवति। यद्यपि तृच् प्रत्ययस्यापि तदेव रूपं भवति, परं तृन् तृचोः कश्चित् स्वरे विशेषः अस्ति। कर्ता कटान्
इत्यत्र कर्ता इत्यस्य कटकरण क्रियाशीलः इत्यर्थः तच्छीलः इत्यभिप्राये कृतः प्रत्ययः कृधातोः तृण् प्रत्यये सार्वधातुकार्थाद्योच्चरेण गुणे इदानीं कृदन्तत्वेन प्रातिपदिकसंज्ञायां प्रथमे एकवचने कर्ता इति रूपं भवति कर्तृसामान्ये विहितः ण्वुल् प्रत्ययः उत्सर्गः अस्ति ण्वुल् तृचौ इत्यनेन विहितः ण्वुल् प्रत्ययः उत्सर्गः अस्ति तृण् तच्छीलार्थे विशिष्य विहितः पुनः असरूपश्च अतः वासरूपो स्त्रियाम् इत्यनेन विकल्पेन बाधकत्वे कदाचित् अस्मिन् अर्थे ण्वुलपि स्यात् कटकरण क्रियाशीलः इत्यभिप्राये इदानीं ण्वुलपि स्यात् इति शङ्कायाम् एषा परिभाषा आरब्धा ताच्छीलिकेषु वासरूपविधिर्नास्ति इति ताच्छीलिकेषु वासरूपविधिः नास्ति इति आक्वेस्तच्छील तद्धर्म तत्साधुकारिषु अर्थेषु खलु अत्र तृण् प्रत्ययः विहितः अतः एतादृशेषु वासरूपो स्त्रियाम् इति परिभाषा न प्रवर्तते अतः विकल्पेन बाधकत्वं नास्ति नित्यं बाधकं भवति बाधकत्वात् अत्र ण्वुल् प्रत्ययः न भवत्येव इति ताच्छीलिकेषु वासरूपविधिर्नास्ति इत्यत्र ताच्छीलिकेषु इति पदमस्ति तस्य कः अर्थः इति चेत् तच्छीले साधुः ताच्छीलिकः तेषु ताच्छीलिकेषु अत्र ताच्छीलिकेषु इत्यत्र सप्तमी अस्ति खलु सप्तम्याः कः अर्थः इति चेत् विषयत्वं सप्तम्यर्थः आक्वेस्तच्छील तद्धर्म तत्साधुकारिषु एतद् तृतीयाध्याये द्वितीयपादे 34 सूत्रमस्ति इतः आरभ्य भ्राजभासधुर्विद्युतोर्जिप्रूजुग्रावस्तुवः क्विपु इति सूत्रपर्यन्तं तच्छीलाधिकारः एतदधिकारविहितेषु प्रत्ययेषु वासरूपविधिः नास्ति अर्थात् तत्र असरूपोपि अपवादप्रत्ययः उत्सर्गस्य नित्यं बाधकः भवति प्रकृते तृण् प्रत्ययः तच्छीलाधिकारे अस्ति अतः अयम् असरूपः अपवादप्रत्ययः उत्सर्गं ण्वुलं नित्यं बाधते अतः तच्छीलार्थे ण्वुलन्तप्रयोग एव न भवति इति निश्चीयते अस्याः परिभाषायाः ज्ञापकं किम् इति किञ्चित् परिशीलयामश्चेत् अस्याः परिभाषायाः ज्ञापकमस्ति निन्दहिंशक्लिशखादविनाशपरिक्षिपपरिरटपरिवादिव्याभाषासु यो वुञ् इति सूत्रेण एकाभ्यः वुञ् विधानं ज्ञापकम् अनेन सूत्रेण एतेभ्यः धातुभ्यः वुञ् प्रत्ययः विहितः यथा निन्दकः हिंसकः क्लिशकः इत्येवन्नी च उदाहरणानि भवन्ति ण्वुल् तृचौ इति सामान्यसूत्रेण ण्वुलैव सिद्धे निन्दकादि ण्वुलैव निन्दकः हिंसकः इत्यादि रूपाणि सिद्ध्यन्त्येव एवं रीत्या सिद्धे पृथक् अनेन सूत्रेण वुञ् विधानं व्यर्थं तद्व्यर्थीभूय इमां परिभाषां ज्ञापयति ज्ञापितायां तु उत्सर्गं ण्वुलं बाधित्वा तच्छीलार्थविहितः अपवादः तृण् प्राप्नोति तृणमपि बाधितुम् अत्र वुञ् ग्रहणम् अतः एतद् वुञ् ग्रहणम् अस्याः परिभाषायाः ज्ञापकं वुञ् विधानम् अस्याः परिभाषायाः ज्ञापकम् अत्र पुनः कश्चित् एवम् आशङ्कां करोति अत्र निन्दकः इति रूपसाधनार्थं वुञ् विधानं नावश्यकम् ण्वुलापि तद्रूपं सिद्ध्यत्येव ण्वुल् तृचौ इति ण्वुलापि
तद्रूपं सिद्ध्यत्येव। अस्तु कश्चित् स्वरे विशेषः भवेद्वा इति चेत् स्वरेपि नास्ति विशेषः। ण्वुलि लिति च इत्यनेन प्रत्ययात् पूर्वस्य उदात्तत्वं भवति इति इत्यर्थकेन स्वरेण पूर्वस्य उदात्तत्वं भवति। वुयि नित्यादिर्नित्यम् इत्यनेन आद्युदात्तत्वं भवति। अतः एकाभ्यः निन्दकः इत्यादिषु स्वरे नास्ति विशेषः। अतः स्वरे विशेषः अस्ति उन्मुल्मयोः इति वक्तुं न शक्यते। अतः वैविधानं व्यर्थमेव। व्यर्थं सत् परिभाषां ज्ञापयत्येव इति निश्चीयते। परिभाषायां ताच्छीलिकेषु इत्यत्र सप्तमी अधिकरणसप्तमी वा उत निर्धारणसप्तमी वा भवतु, उभयथापि अत्र परिभाषा न प्रवर्तते। यतः उभयोः ताच्छीलिकत्वे एव अस्याः प्रवृत्तिः इति लभ्यते। निन्दकः इत्यादि स्थलेषु ण्वुलः अताच्छीलिकत्वात् ज्ञापनोत्तरं विग्रहणस्य स्वांसे चारितार्थ्यं न संभवति खलु इति चेत् उच्यते। परिभाषायां ताच्छीलिकेषु इति विषयसप्तमी इति ग्रन्थकारस्य आशयः। विषयता च उत्सर्गापवादयोः उभयोः ताच्छीलिकत्वम् अपवादस्य वा। उत्सर्गस्य ताच्छीलिकत्वं न असंभवात्। यतोहि तद् उत्सर्गशास्त्रमित्येव उच्यते। यत् सामान्यं भवति तदेव शास्त्रम् उत्सर्गशास्त्रं भवति। ताच्छीलिकत्वम् इति यदा कथयामः तदानीं तद् उत्सर्गशास्त्रमेव न भवितुमर्हति, असंभवात्। अतः उत्सर्गस्य ताच्छीलिकत्वं वक्तुं न शक्यते, असंभवात्। तथा च अपवादस्य ताच्छीलिकत्वं सर्वथा अपेक्षितम्। तेन ताच्छीलिकानाम् अपवादानां ताच्छीलिकैः अताच्छीलिकैः उत्सर्गैः वासरूपविधिः न इति परिभाषायाः निष्कृष्टः अर्थः। उत्सर्गापवादयोः उभयोः ताच्छीलिकत्वे एव अस्याः परिभाषायाः प्रवृत्तिः इति स्वीकारादेव कम्रा कमना इति द्वयोः रूपयोः यदि तथा स्वीकारे कम्रा कमना इति द्वयोः रूपयोः असिद्धिः भवति। उत्सर्गापवादयोः उभयोः ताच्छीलिकत्वे एव अस्याः परिभाषायाः प्रवृत्तिः इति स्वीकारे कम्रा कमना इति द्वयोः रूपयोः असिद्धिः भवति। तयोः रूपयोः सिद्धिः एवं नमिकम्पि स्म्यजश कमहिंसदीपूरः इत्यनेन नम्यादिभ्यः सप्तभ्यः रप्रत्ययः तच्छीलार्थे विहितः। रप्रत्ययः विशिष्य तत्तद्धातूच्चारणेन विहितः। अतः रप्रत्ययः अपवादः भवति। कमधातोः रप्रत्यये कमुर कम्र इति जाते अदन्तत्वात् टापि स्त्रीत्वविवक्षायां टापि कम्रा इति रूपं भवति। अनुदात्तेतश्च हलादेः इत्यनेन अनुदात्तेभ्यः हलादिभ्यः युज् विहितः। अयञ्च उत्सर्गः भवति। अनयोः उभयोः असरूपत्वात् ताच्छीलिकत्वेन च परिभाषायाः प्रवृत्तौ नित्यं बाधकत्वे कम्रा इत्येव स्यात्। यतोहि विषये अपवाद प्रत्ययः अस्ति रप्रत्ययः, अतः कम्रा इत्येव रूपं स्यात्, न तु कमना। अतः उभयोः अताच्छीलिकत्वे अस्याः परिभाषायाः प्रवृत्तिः न भवति इति निश्चीयते। एषा परिभाषा अनित्या इति इदानीं निरूप्यते। एषा परिभाषा
सूददीपदीक्षश्च इति सूत्रेण दीपेः युज्निषेधेन अनित्या। कथम् इति चेत् उच्यते दीपधातोः नमिकम्पि स्म्यजश कमहिंसदीपो रः इत्यनेन तच्छीलार्थे विहितः। तच्छीलार्थे विहितेन रप् अनेन प्रत्ययेन अनुदात्ते तस्य हलादेः इति युचः बाधादेव युज्निषेधे सिद्धे सूददीपदीक्षश्च इति सूत्रे दीपग्रहणं व्यर्थम्। तद्व्यर्थीभूय अस्याः परिभाषायाः अनित्यत्वं ज्ञापयति। अनित्यत्वे तु विकल्पेन युज्निषेधे प्राप्ते इदानीं ताच्छीलिकेषु वासरूपविधिः नास्ति इति परिभाषा अनित्या खलु। अतः विकल्पेन युज्निषेधः प्राप्नोति नित्यन्न निषेधे प्राप्ते नित्यं युज्निषेधार्थं दीपग्रहणं स्वांसे चरितार्थम्। अतः कम्रा कमना इति द्वयोः रूपयोः सिद्धिः भवति इति।